हरि ओम्। हरि हरि ओम्। हरे ओम्। श्रीशुकोवाच हरि ओम्। जितासनो जितश्वासो जितसङ्गो जितेन्द्रियः स्थूले भगवतो रूपे मनः सन्धारयेद्धिया विशेषस्तस्य देहोऽयं स्थविष्टश्च स्थवीयसाम् यत्रेदं दृश्यते विश्वं भूतं भव्यं भवच्चयते आण्डकोशे शरीरेऽस्मिन् सप्तावरणसंयुते वैराजपुरुषो योऽसौ भगवान् धारणाश्रयः मनोनिर्विषयं युङ्क्त्वा तदकिञ्चिन्न संस्मरेत् पदं तत्परमं विष्णोः मनो यत्र प्रसीदते रजस्तमोभ्याम् आक्षिप्तं विमूढं मन आत्मनः यच्छेद्धारणया धीरो हन्ति या तत्कृतं मलं यस्यां सन्धार्यमाणायां योगिनः भक्तिलक्षणः आशु सम्पद्यते योगः आश्रयं भद्रवीक्षतः राजोवाच यथा सन्धार्यते ब्रह्मन् धारणा यत्र सम्मता यादृशी वा हरेदाशु पुरुषस्य मनोमलम् इति राजा इदानीं प्रश्नं पृष्टवान्। अत्र अयं विचारः विशेषरूपेण भागवते सुस्पष्टतया उक्तम्। मध्वाचार्यैः धारणा यमनियम आसन प्राणायाम प्रत्याहार धारण ध्यान समाधिः इति अष्टांगयोग विषये तंत्रसारे ग्रंथे एतत् सर्वं विवृतं वर्तते। तत्र धारणा नाम का इति उक्त्वा खण्डस्मृतिः धारणा स्यात् अखण्डं ध्यानमुच्यते इति उक्तम्। एवञ्च खण्डस्मृतिः धारणा भवति, अखण्डस्मृतिः ध्यानं भवति इति उक्तम्। एवञ्च तत्र खण्डस्मृतिः नाम का इति प्रश्नम् उद्भाव्य तत्र व्याख्याकारैः द्विधा व्याख्यातं दृश्यते। खण्डस्मृतिः नाम किञ्चित् किञ्चित् कालपर्यन्तं भगवतः स्मरणं, मध्ये पुनः विच्छेदः, पुनः स्मरणं, पुनः विच्छेदः इति यदि भवति इयं स्मृतिः खण्डस्मृतिः, इदं स्मरणं खण्डस्मरणं भवति इति एकम् उक्त्वा अपरता व्याख्यानं तत्र कृतं। खण्डस्मृतिः नाम एकैकस्य भगवतः अवयवस्य निरन्तर स्मरणमेव खण्डस्मृतिः। अखण्ड भगवतः अखण्डदेहस्य स्मरणं ध्यानं भवति इति अपरतापि व्याख्यानं कृतम्। तत्र किं व्याख्यानम् अस्माभिः स्वीकरणीयम् इति प्रश्ने अत्र इदानीम् उत्तरं भागवते द्वितीयस्कन्धे अत्र उत्तरं दत्तं। तत्रैका अवयवं ध्यायेत् अव्युच्छिन्नेन चेतसा मनोनिर्विषयं युङ्क्त्वा तदक्किञ्चिन्न संस्मरेत् इति पदं तत्परमं विष्णो मनो यत्र प्रसीदते रजस्तमोभ्याम् आक्षिप्तं विमूढं मनः आत्मनः यच्छेद्धारणया धीरो हन्ति या तत्कृतं मलं यस्यां सन्धार्यमाणायां योगिनः भक्तिलक्षणः आशु सम्पद्यते योगः आश्रयं भद्रमीक्षतः इत्येतेषु श्लोकेषु एतत् सुस्पष्टम् उक्तम् अवगम्यते अस्माकं। किम् इति चेत् ये किञ्चित् कालपर्यन्तं स्मरणं, पुनः विस्मरणं, पुनः स्मरणम्, इयं स्मृतिः इदं स्मरणं खण्डस्मरणम्, इयं स्मृतिः खण्डस्मृतिः न भवति। किन्तु भगवदवयवाः सन्ति। भगवान् ज्ञानानन्दात्मकः भगवान् यद्यपि ज्ञानानन्दस्वरूपी वर्तते, अथापि ज्ञानानन्दस्वरूपत्वेपि भगवतः अवयवाः सन्ति। अवयवानाम् अवयविनश्च अभेदो वर्तते। विशेषभेदेन विशेषपदार्थेन वयं अयं भगवतः करः, अयं भगवतः पादः, इदं भगवतः शिरः
इति व्यवहारमपि कर्तुं शक्यते। एवञ्च व्यवहारोपयोगित्वेन विशेषाख्यः पदार्थः अस्माभिरङ्गीकृतः। सर्वैरपि एतदङ्गीकरणीयमेव भवति। अतः भगवान् गुणवान् भवति, गुणस्वरूपोऽपि भवति। सत्यं ज्ञानमनन्तं ब्रह्मा इति सत्यस्वरूप ज्ञानस्वरूप आनन्दस्वरूपत्वं भगवतः उच्यते। तद्वदेव आनन्दं ब्रह्मणो विद्वान् आनन्दवान् इत्युच्यते। आनन्दी भवति आनन्दः इति। आनन्दः अस्मिन् भगवति आनन्दो वर्तते इत्यपि व्यवहारः वर्तते। एवञ्च भेदव्यवहारोऽपि वर्तते, अभेदोऽपि वर्तते। एवञ्च भगवतः तस्य गुणाश्च तद्गुणानाञ्च कः सम्बन्धः इति चेत् अभेदसम्बन्धः। एवञ्च भेदव्यवहारः दृश्यते किल इति प्रश्ने स तु भेदव्यवहारः विशेषमाश्रित्य अस्माभिः भेदव्यवहारः क्रियते इति अस्माभिः उच्यते। अतः ज्ञानानन्दमयस्यापि भगवतः श्रीकृष्णस्य अवयवाः सन्ति। अयं दक्षिणपक्षः अयमुत्तरपक्षः आनन्द आत्मा इदं पुच्छं प्रतिष्ठा तदप्येतश्लोको भवति इति वेदेपि तैत्तरीय उपनिषदपि अयमुत्तरपक्षः इत्यादि रूपेण भगवतः अवयवानां निर्देशः कृतो वर्तते। यद्यपि भगवान् आनन्दमयः, ज्ञानमयः, चैतन्यमयः, विज्ञानमयः, अथापि तत्र गुणाः सन्ति इति वक्तुमपि विशेषबलात् अस्माकं युज्यते। परन्तु गुणानां गुणिनः भगवतः गुणानाम् आनन्दादिगुणानाञ्च अत्यन्त अभेद एव वर्तते। एवञ्च भेदव्यवहारस्तु विशेषाख्यपदार्थः तत्र वर्तते। अतः भेदव्यवहारं कर्तुं शक्यते इति अस्माकं सिद्धान्तः वर्तते। अतः भगवतः अवयवाः सन्ति। एवञ्च एकैकम् अवयं स्वीकृत्य अविच्छिन्नया धारणया इति तदेव उक्तम्। अव्युच्छिन्नेन चेतसा ध्यायेत्, तत्रैकावयवं ध्यायेत् अव्युच्छिन्नेन चेतसा मनो निर्विषयं युङ्क्त्वा ततः किञ्चन न संस्मरेत् इत्युक्तम्। एवञ्च यः योगी भगवतः पादं वा करं वा शिरः वा इति एकैकम् अवयवं स्वीकृत्य अखण्डरूपेण तत्स्मरणं तद्गुणादिस्मरणं यदि क्रियते, तत्र अन्यविषयाः तस्मिन् प्रसङ्गे अन्यविषयाः तन्मनसि न प्रतिभासन्ते। एवञ्चेत् धारणा इति सा स्मृतिः धारणा भवति इति अत्र स्पष्टतया धारणा नाम का इति अत्र उक्तम्। अनन्तरं ध्यानं नाम किं? ध्यानं नाम खण्डस्मृतिः धारणा स्यात्, अखण्डा ध्यानम् उच्यते। अखण्डा स्मृतिः भवेत्। अखण्ड भगवतः अखण्ड देहविषयक अखण्डा स्मृतिः ध्यानं भवति। एवञ्च सर्वत्र विदितात्मनाम् इति वर्तते। अग्नौ क्रियावतां विष्णुः योगिनां हृदये हरिः प्रतिमासु अप्रबुद्धानां सर्वत्र विदितात्मनाम् इति आचार्यैः तत्र तत्र भाष्ये उक्तम्। एवञ्च योगिनः किं कुर्वन्ति? ब्रह्माण्डव्यापी भगवतः यद्रूपं वर्तते तद्रूपं पूर्णरूपेण पश्यन्ति। निरन्तरं पश्यन्तः एव आनन्दम् अनुभवन्ति योगिनः। तदानीं या स्मृतिः भगवत्स्मृतिः तेषां वर्तते सा स्मृतिः एव ध्यानम् इत्युच्यते।
एवञ्च अखण्डदेहस्य अखण्डस्मृतिः ध्यानं भवति। खण्ड अवयवस्य खण्डस्य अर्थात् भगवतः एकैकस्य अवयवस्य अखण्डस्मृतिः धारणा भवति। एवञ्च खण्डस्मृतिः धारणा स्यात् अखण्डा ध्यानमुच्यते इति तदेव उक्तम् इति ज्ञातव्यम्। अनन्तरं राजोवाच, राजा प्रश्नं कृतवान्, यथा सन्धार्यते इत्यत्र यथा इति शब्दः, यादृशी शब्दः, यत्र इति शब्दश्च प्रश्नार्थकः वर्तते। एवञ्च सर्वे यच्छब्दाः अत्र प्रश्नार्थाः, अतः यतश्चोदेति सूर्यः इति श्रुतौ एव उक्तम्। अत्र यच्छब्दार्थकः प्रश्नार्थकः यच्छब्दः इति व्याख्याने स्पष्टमुक्तम्। अतः यच्छब्दस्य प्रश्नार्थकत्वं युज्यते। एवञ्च कुत्र एतादृशप्रयोगः प्रश्नार्थक यच्छब्दस्य प्रयोगः कुत्र वर्तते इति प्रश्ने अत्र वर्तते। पश्यताम्, यथा सन्धार्यते इत्यस्य अर्थः कः? यथा इत्यस्य कथम् इत्यर्थः। कथं सन्धार्यते इत्यर्थः। यत्र इत्यस्य कुत्र इत्यर्थः। यादृशी इत्यस्य कीदृशी इत्यर्थः। एवञ्च प्रश्नार्थ अनेके प्रश्नाः राज्ञा अत्र पृष्टाः, तस्य उत्तरं ददाति अयं शुकाचार्यः। सः वदति, इदानीं कर्मप्राप्तत्वात् यादृशी इति प्रश्नं प्रतिवक्ति। यादृशी नाम कीदृशी इत्यर्थः। अत्र प्रश्नः कृतः तेन, कीदृशी वा हरेदाशु पुरुषस्य मनोमलम् इति वर्तते। पुरुषस्य मनः मलं कीदृशी हरेत् आशु, यादृशी इत्यस्य कीदृशी हरेत्, कीदृशी स्मृतिः पुरुषस्य मनः मलं हरेत्, आशु हरेत् इत्यर्थः। इदानीम् एवञ्च तदुत्तरम् इदानीं दीयते। जिता अत्र श्लोकः कः? जितासनो जितश्वासः जितसङ्गो जितेन्द्रियः इति उक्तम्। जितासनः इति तत्र तस्य अर्थः कः? इदानीं जितासनः आसने जयं प्राप्नुयात्। उक्तधारणायां धारणा नाम का इति उक्तम्। विषयाजिबुभुत्सया राजा पृच्छति यथा इति। अत्र एवञ्च जितासनः एतत् सर्वम् अस्माभिः उक्तम्। धारणायाः पूर्वं मनोजय साधनत्वेन उक्ता सा धारणा। यथा कथं, यथा इत्यस्य कथं, केन अंगकलापेन युक्ता इति कर्तव्यता प्रश्नः। यत्र इति कुत्र इति विषय प्रश्नः। किम् इति मनोदय अनंतर भावी स्वयोग्य धारणा विषये भगवद्रूपे प्रश्नः इत्यर्थः। इदानीम् उत्तरं किम् अत्र उच्यते इति चेत् जितासनः इत्यादौ किं तस्य उत्तरम् इति न प्रतीयते। अतः तद्विविच्य दर्शयति। जितासनः इत्यस्य अर्थः सुलभः वर्तते। जितम् आसनं येन सः जितासनः, वशीकृत आसनः इत्यर्थः। अनन्तरं जितश्वासः इति वर्तते। जितः श्वासः येन सः जितश्वासः। अनन्तरं जितसङ्गः, जितः पराजितः
संगः संगः नाम विषय पदार्थेषु स्नेहः येन सह जितसंगः इति भवति अर्थात् विरक्तः इत्यर्थः जितसंगः जितानि इन्द्रियाणि येन सह जितेन्द्रियः स्थूले भगवतः रूपे मनः संधारयेत् धिया इति इदानीम् उत्तरं स्थूले स्थूले नाम विराण्नामक ब्रह्मदेह अंतर्गते स्थूले भगवतः रूपे भगवतः सृष्टिकाले भगवतः रूपं वर्तते तद्रूपं कुत्र वर्तते ब्रह्म वर्तते साक्षात् चतुर्मुख ब्रह्म वर्तते चतुर्मुख ब्रह्मणः देहस्य नामधेयं किं विराट् इति अर्थः एवञ्च विराण्नामक ब्रह्मदेह अंतर्गतः विष्णोः देहः कश्चन वर्तते तस्य देहस्यापि नाम विराट् इत्येव तद् स च देहः स्थूलदेहः इति उच्यते अतः अत्र भगवतः स्थूले रूपे इति तदुक्तम् स्थूले रूपे मनः संधारयेत् धिया अर्थात् भगवतः जगद् विश्वव्यापृतं यत् विराट् रूपं ब्रह्मान्तर्गतं रूपं वर्तते तस्मिन् रूपे योगिनः किं कुर्वन्ति अस्माकं मनः तत्र संधारयेत् इति अत्र उत्तरं दत्तं कीदृशः सः कः संधारयति इति चेत् यः जितासनो भवति जितश्वासो भवति जितसंगो भवति जितेन्द्रियो भवति एतत् सर्वं भगवति संधानं यद्वर्तते तस्मात् संधानात् पूर्वम् अस्माकं जितासनत्वं भवेत् जितश्वासत्वं जितसंगत्वं जितेन्द्रियत्वम् इत्येतत् सर्वम् अस्माकम् आवश्यकं भवति इति अत्र उक्तम् एवञ्च अत्र एकैकस्य प्रश्नस्य अत्र उत्तरं सर्वं दत्तम् इति अस्माभिः अत्र यत् शब्दः प्रश्नार्थः इत्युक्तम् एवञ्च तादृशः धारणायाः पूर्वं किं करणीयम् इति प्रश्नस्य उत्तरम् एतत् धारणायाः पूर्वं मनोजयः सम्पादनीयः मनसि अस्माकं जयः भवेत् एवञ्च तदेव उक्तं जितेन्द्रियत्वम् इति उक्तं मनोजय साधनत्वेन उक्ता सा धारणा यथा केन अंगकलापेन युक्ता तदेव उक्तं मनोजय अनन्तरं किं करणीयं स्वयोग्य धारणा विषये भगवद्रूपे मनोजय साध्यतया पूर्वमुक्तत्वेन तत्र भगवद्रूपं किम् इति चेत् स्थूले भगवतः रूपे इति एतत् उक्तम् एवञ्च अत्र जितासनः भवेत् आसने अस्माकं जयः भवेत् पद्मासनम् आवश्यकं वा वीरासनं वा भद्रासनं वा किम् आसनम् आवश्यकं भवति भगवत् स्मरणार्थम् इति चेत् सामान्यरूपेण श्रीकृष्णः नात्युच्छ्रितं नातिनीचं चेलाजिन कुशोत्तरम् इति तत्र आसनस्य व्यवस्थां श्रीकृष्णः उक्तवान् ब्रह्मसूत्रे पुनः किमुच्यते ओम आसीनः संभवात् ओम इत्युक्तम् सूत्रमेव वर्तते उपविश्य आसने युञ्जात् इति तदेव कृष्णः उक्तवान् अतः आसनम् आवश्यकम् इत्युक्तम् स्वस्त्यासनं वीरासनं पद्मासनं वा आवश्यकम् इत्युक्तम् अनन्तरम् अधिकरणरचनानन्तरं टीकाकृत्पादैः अन्ते किमुच्यते यादृशस्य आसनस्य स्वीकरणेन अस्माकं
भगवत् स्मरणार्थम आनुकूल्यं भवति तादृशम् आसनं स्वीकरणीयम्। पद्मासनम् इत्येव नियमः नास्ति। वीरासनं, पद्मासनं, स्वस्तिकासनम् इति मास्तु नियमः। नियमो मास्तु। यादृशस्य आसनस्य स्वीकरणेन अस्माकं सुखं भवति। मनः भगवती संप्रसादनार्थं, मनः भगवती संधानार्थं यादृशम् आसनम् अस्माकं सुखं भवति तादृशम् आसनं स्वीकरणीयम् इति लिखितं वर्तते। देशः कः भवेत्? पर्वताग्रे गन्तव्यं वा, नदीतीरं प्रति गन्तव्यं वा? नैव। यत्र मनो यत्र प्रसीदति, भवतां मनः यत्र प्रसन्नतां गच्छति तत्रैव उपविश्य भगवतः निरन्तरस्मरणं कर्तुं शक्यते। एवञ्च गंगातीरे पर्वताग्रे इत्यादि उक्तं किल पुराणादिषु इति चेत् गंगातीरं प्रति गन्तव्यं, वृन्दावनं प्रति गन्तव्यं, पर्वताग्रं प्रति गन्तव्यम् इत्यादिकं वर्तते पुराणेषु। तत् कुतः उक्तम् इति चेत् यस्य पुरुषस्य स्वगृहे स्थित्वा भगवती मनः आधातुं नैव शक्यते, तेषां तादृशानां पुरुषाणां कृते गंगातीरं प्रति गच्छेत्, पर्वताग्रं प्रति गच्छेत्, निर्जनस्थलं प्रति गच्छेत् इत्यादिकम् उक्तम्। यस्य पुरुषस्य स्वस्मिन्नेव गृहे एकत्र स्थित्वा मनः भगवती आधातुं शक्यते चेत् तद्गृहमेव वरम्। पुनः नदीतीरं प्रति गन्तव्यम् इति नास्ति नियमः इति उक्तं वेदव्यासैः। ओम यत्रैकाग्रता च ओम इत्येव ब्रह्मसूत्रं वर्तते चतुर्थाध्याये। तत्र यत्र एकाग्रता भवति अस्माकं मनसः तत्रैव तिष्ठेत्, पुनः अन्यत्र गन्तव्यम् इति नियमः नास्ति इति उक्तम्। अतः जितासनो जितश्वासः जितसंगो जितेन्द्रियः स्थूले भगवतो रूपे मनस्सन्धारयेत् धिया इति उक्तम्। एवञ्च योगी किं कर्तव्यम् इति चेत् एवं रूपेण आसनजयः, श्वासजयः, विषयपदार्थेषु संगत्यागः, इन्द्रियाणाम् उपरि जयः, एतत् सर्वम् आरम्भे सम्पाद्य अनन्तरं भगवतः ब्रह्मान्तर्गत विराट रूपे मनः धिया संधारयेत्, बुद्ध्या मनः संधारयेत् इति एतदत्र उक्तम्। विशेषस्तस्य देहोऽयं स्थविष्टश्च स्थवीयसाम् यत्रेदं दृश्यते विश्वं भूतं भव्यं भवच्चयत् इति। क्रमप्राप्तत्वात् इदानीं यादृशी यथा इति प्रश्नस्य उत्तरं कथं धारणा कथं सम्पादनीया इति प्रश्नस्य प्रथमतः इदानीम् उत्तरम् उक्तम्। इदानीं द्वितीयप्रश्नस्य उत्तरं यादृशी इति वर्तते। यादृशी नाम कीदृशी धारणा भवेत् इति उक्तम्। तस्य प्रश्नस्य इदानीम् उत्तरं दीयते। विशेषस्तस्य देहोऽयम् इति। यदिदं भूतं भव्यं भवच्च जडाजडं तद्विश्वम्, एतद् भूतं भव्यं भवत् इदानीं वर्तमानकालेऽपि चेतनाचेतनात्मकं यद् विश्वम् अस्माकं दृष्टिगोचरं भवति, यत्र अंडकोशे दृश्यते, ब्रह्मांडे ब्रह्मांडकोशे इदं विश्वम् अस्माकं दृश्यते। एवञ्च सोऽयं स्थवीयसाम् अत्यंत बृहद्गात्राणां स्थूलानां स्थूलतराणां सकाशात् सः स्थविष्ठः। यद्यत् स्थूलम् इति जगति वर्तते, स्थूलतमाः इति यद्वर्तते,
पदार्थाः दृश्यन्ते तेभ्योऽपि अत्यन्तं स्थूलतमः कः भगवान् विष्णुः इति ज्ञातव्यम्। तदेव श्रुतौ उक्तम् अनोरणीयान् महतो महीयान् इति उक्तम्। एवञ्च तदेव अत्र उच्यते स्थविष्टश्च स्थवीयसाम्। स्थवीयसां पदार्थानां मध्ये अयं भगवान् विष्णुः स्थविष्टः अत्यन्तं स्थूलतमः। विशेषः इत्यस्य अंडकोशः शिलालक्षणप्रतिमावत् तस्य तदन्तस्तस्य हरेः देहः। अंडकोशः वर्तते, ब्रह्माण्डः इति वर्तते, ब्रह्माण्डकटाहः इति उच्यते। ब्रह्माण्डमध्ये भगवतः विराट् रूपं वर्तते। कथं नाम इदानीं काचित् शिलाप्रतिमा वर्तते। शिलाप्रतिमायां भगवान् सन्निहितो वर्तते वा न वा? यथा भगवान् शिलाप्रतिमायां सन्निहितो वर्तते तद्वदेव ब्रह्माण्डः एव काचित् बृहती प्रतिमा तस्यां प्रतिमायां सन्निहितो वर्तते, अंतर्वर्ती वर्तते। कः? भगवान् विराट् नामक भगवान् विष्णुः इति ज्ञातव्यम्। एवञ्च हरेः देहः कुत्र वर्तते इति चेत् ब्रह्माण्डमध्ये एव वर्तते। अत्यन्तं स्थूलतमः वर्तते। सर्वब्रह्माण्डम् अपि अयं देहः व्यापी वर्तते, न तु साक्षात् देहः इत्यर्थः। प्रतिमा ब्रह्माण्डः इति उक्तं। ब्रह्माण्डः एव भगवतः देहः न प्रतिमा। सा प्रतिमायाम् अन्तर्गतः अयं भगवान् केवलं। यतः ब्रह्माण्डो यः वर्तते अथवा ब्रह्माण्डं यद्वर्तते तद् ब्रह्माण्डं जडात्मकं, चेतनात्मकं ब्रह्माण्डं जडात्मकं वर्तते। एवञ्च भगवतः जडात्मकदेहो नास्ति, अतः ब्रह्माण्डमेव भगवान् न। ब्रह्माण्डमध्ये ब्रह्माण्डान्तर्वर्ती अत्यन्तं स्थवीयसां स्थविष्टश्च भगवतः देहः ज्ञानानन्दात्मकः देहः वर्तते इति ज्ञातव्यम्। तदुक्तं शिलावत्तस्य देहोऽयम् आण्डकोशस्तु सा वृतिः। शिलावत् तस्य देहः अयम्, आण्डकोशस्तु शिलावत् तस्य देहः। तदेव उच्यते सावृतिः इति। अतः भगवतः जडात्मकदेहः अस्माकं यथा जडात्मकदेहः वर्तते तादृश जडात्मकः देहः नास्ति। देहस्य देहिनश्च अभेदः, परन्तु अस्माकं पुनः अयं 24 तत्त्वात्मकः अयं यः देहः वर्तते, अयं देहः स्थूलः देहः वर्तते, अयं जडात्मकः वर्तते। अंतस्थितः आत्मा सः चेतनात्मकः चैतन्यरूपी वर्तते। एवञ्च चैतन्यरूपिणः आत्मनः जडात्मकः देहः आवरकत्वेन अस्माकं यथा दृश्यते तथा भगवतः नास्ति, परन्तु ब्रह्माण्ड मध्ये भगवान् सन्निहितो वर्तते इत्येव तत्र वक्तव्यम्। विशेषतस्य देहोऽयं स्थविष्टश्च स्थवीयसाम् यत्रेदं दृश्यते विश्वं भूतं भव्यं पवच्चयते इति श्रीशुकाचार्यः सम्यक् उवाच। हरये नमः। श्रीकृष्णार्पणमस्तु। आचार्य हाँ। किञ्चित् तत्र स्पष्टीकुरुतां कृपया। स्थवीयसां
इत्युक्ते इत्युक्ते स्थूलतराणां स्थूलतरम् स्थूल स्थूलतराणां स्थूलतराणां स्थूलः स्थूलः स्थूलतरः हम्म, स्थूलतमः स्थूलतमः स्थूलना स्थूलतराणां हम्म, स्थूलतराणां सकाशात् स्थविष्टः अयं स्थूलतमः स्थूलतमः तदेव उक्तं महतो महीयान् महतो मह्यान् तदेव एवं महत्पदार्थानां मध्ये महत्तमः कः भगवान् एव इत्यर्थः अस्तु अस्तु धन्यवादः हरे नमः हरये नमः हरये नमः। हरे नमः अस्मिन् द्वितीये अध्याये पूर्णरूपेण तात्विकविचाराः एव प्रतिभासन्ते अत्र कथा नास्ति केवलं तात्विकविचाराः एव अत्र सुष्ठु निरूपिताः एवम् अस्तु नमो नमः